ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆ. ಈ ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆಯಂದು ಎರಡು ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಶುಭಯೋಗಗಳಾದ ಸುಕರ್ಮಾಯೋಗ ಹಾಗೂ ಧೃತಿಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ ಮತ್ತು ಇವತ್ತು ಕೃತಿಕಾ ನಕ್ಷತ್ರವೂ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ತುಂಬಾ ಬೇಗ ಫಲ ಕೊಡುವ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಪಿತೃನಿವಾರಣ ಮಂತ್ರ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಸಕಲ ಪಿತೃದೋಷ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಪರಿಹಾರವಾಗ್ತದೆ, ಶತ್ರು ಕಾಟ ದೂರವಾಗ್ತದೆ, ಅಕ್ಷಯ ಧನ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಅಂದ್ರೆ ಜೀವನ ಪೂರ್ತಿ ಖಾಲಿಯಾಗದೇ ಇರುವಷ್ಟು ಹಣ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಅಂತ. ಪಿತೃದೇವರ ಆಶೀರ್ವಾದದಿಂದ ಸದಾ ರಕ್ಷಣೆ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸುಖ ಸಂತೋಷ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇವತ್ತು ತಪ್ಪದೆ ಪಿತೃದೇವರಿಗೆ ಕಪ್ಪು ಎಳ್ಳು ಮಿಶ್ರಿತ ಜಲವನ್ನು ದಕ್ಷಿಣ ದಿಕ್ಕಿಗೆ ಮುಖ ಮಾಡಿ ಅರ್ಪಿಸಿ. ಸುಕರ್ಮಾಯೋಗದಿಂದ ಕೆಲಸಗಳಲ್ಲಿ ಅಡೆತಡೆಗಳಿಲ್ಲದೆ ಜಯ ಸಿಗ್ತದೆ, ಶಾಂತಿ, ದಯೆ ಹಾಗೂ ಉತ್ಸಾಹ ದೊರೆಯುತ್ತದೆ. ಧೃತಿಯೋಗದಿಂದ ಉತ್ತಮ ಆರೋಗ್ಯ, ಮಾಡುವ ಕೆಲಸದಲ್ಲಿ ಜಯ, ಪರಿವಾರದಲ್ಲಿ ಶಾಂತಿ ಹಾಗೂ ಪ್ರೌಢತೆ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ವಟವೃಕ್ಷ ಯಾವ ದೇವರ ರೂಪ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ರೂಪ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಘು ಕೆ ಭಟ್. ರಘು ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆ ಯಾವ ಮಾಸದ ಕೊನೆಯ ದಿನ? ಎ ಚೈತ್ರ ಮಾಸ, ಬಿ ವೈಶಾಖ ಮಾಸ, ಸಿ ಜ್ಯೇಷ್ಠ ಮಾಸ, ಡಿ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪಿತೃ ನಿವಾರಣ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಪಿತೃದೇವತಾಭ್ಯೋ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रं नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन् नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अक्षय्यस्य सदा दात्रन्नमस्येऽहं कृताञ्जलिः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्।